नमस्ते रुद्रमन्य वा उतो कैशवे नमः नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः नमोस्तु नीलग्रीवाय सहस्राक्षाय ते नमः सहस्रबाहवेतुभ्यं नमो मेडुष्टमाय ते कपर्धिने नमस्तुभ्यं कालरूपाय ते नमः नमस्ते चात्तशस्त्राय नमस्ते शूलपानये हिरण्यपानये तुभ्यं हिरण्यपतये नमः नमस्ते वृक्षरूपाय हरिकेशाय ते नमः पशूनां पतये तुभ्यं पदीनां पतये नमः पुष्टानां तुभ्यं क्षेत्राणां पतये नमः आततायि स्वरूपाया वनानां पतये नमः रोहितायस्तपतये वृक्षाणां पतये नमः नमस्ते मन्त्रिणे साक्षात् कक्षानां पतये नमः ओषधीनां च पतये नमः साक्षात्परात्मने उच्छेर्घोषाय देवाय पत्तीनां पतये नमः सत्त्वानां पतये तुभ्यं वनानां पतये नमः सहमानाय शान्ताय शङ्कराय नमो नमः आदीनां तुभ्यं व्यादीनां पतये नमः कुकुबाय नमस्तुभ्यं नमस्तेऽस्तु निशङ्गिनि स्तेनानां तुभ्यं, तुभ्यं कृत्रिमाय नमो नमः तस्करणां नमस्तुभ्यं पतये पापहारिणि वञ्चते परिवञ्चते स्थायूनां नमः नमो निचेरवेतुभ्यम् अरण्यपतये नमः पुष्णीशने नमस्तुभ्यं नमस्ते परमात्मने विस्तृताय नमस्तुभ्यम् आसीनाय नमो नमः शयनाय नमस्तुभ्यं सुषुप्ताय नमो नमः प्रबुद्धाय नमस्तुभ्यं स्थिताय परमात्मने सभारूपाय ते नित्यं सभायाः पतये नमः నమ శివాయ సాంబాయ బ్రహ్మణే సర్వసాక్షినే ఈ శ్లోకాన్ని మీరు శివలింగానికి అభిషేకం చేస్తున్నప్పుడు చదవాలి